ओम नमो देव्यै महादेव्यै शिवायै सततं नमः नमः भगवते भद्राय यताः प्रणतां रुद्राय नमो नित्याय गौरीधात्रे नमो नमः योगाय चेतरूपिण्यै सुतायै सततं नमः कल्याणे प्रणतां वृद्धे सिद्धे कुर्मो नमो नमः निरुपे गुरुतां लक्ष्मी सर्वाण्येते नमो नमः दुर्गायै दुर्गपाराय साराय सर्वकारिणे शिवाय तदेव कृष्णाय धूम्राय सततं नमः मणि सौम्या निरोधाय तस्यै नमो नमः नमो जगत्प्रतिष्ठाय देवे तस्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः ओम श्री सर्वभूतेषु विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु रत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इंद्रियाणामधिष्ठात्रे भूतानां जगदेषु या भूतेषु सुतं तस्यै देव्यै नमो नमः चित्तरूपेण या कर्तव्यव्याप्यस्ता जगत् नमस्तस्यै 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 नमो नमः संशया तथा सुरेन्द्रेण दिने सुते गिधारो सुसाना सुभे सुरेश्वरी स्वामिभद्राण्यभियन्तु यासामृतं गोत्वत्ते जनाभिधेरस्माभिदेशात् स्वे नमस्ते यादस्मृताक्षणमेवान् सर्वापदोमतीनां प्रमोदिः अमृताभिषेकोऽस्तु अस्तु अमृताभिषेकः पुनः उत्तरे निर्माल्यविसृज्य